इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रधानमन्त्री नरेन्द्र मोदी श्वः चतुर्णां राज्यानां यात्रायां 70,000,000,000 अधिकानां कासाञ्चित् परियोजनानाम् उद्घाटनं लोकार्पणं च करिष्यति। केन्द्रप्रशासनेन 14 शारदीयशस्यानां न्यूनतम समर्थन मूल्यं MSP इति वर्धापितम्। प्रधानमन्त्री स्वतन्त्रता सेनान्याः विनायक दामोदर सावरकरस्य जयन्त्यां तस्मै श्रद्धाञ्जलिम् अर्पितवान्। विदेश सचिवः विक्रम मिसरी अमेरिकायाः अवर सचिवेन जेफ्री केस्लरेण सह अमिलत्। ऋतुविभागेन प्रोक्तं यत् वर्षस्य प्रावृट् काले सामान्यात् अधिका वर्षा सम्भाव्यते। अपि च हॉकी स्पर्धायां भारतीय कनिष्ठ महिलादलम् अर्जेन्टीना देशं 2-0 पुरस्तात् पराजितवत्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्वः चतुर्णां राज्यानां यात्रायां 70,000,000,000 अधिकानां कासाञ्चित् परियोजनानाम् उद्घाटनं लोकार्पणं च करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः सिक्किम, पश्चिम बंगाल, बिहार, उत्तरप्रदेश प्रदेशानां यात्रायां भविता। द्विदिवसीयस्यां यात्रायाम् असौ अनेकासां विकास परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति, यस्याः सर्वं समेत्य 70,000,000,000 अपि अधिकः व्ययः अस्ति। सिक्किम यात्रायाः समये प्रधानमन्त्री सिक्किमस्य स्थापनायाः पश्चात् वर्षाणि यत्र प्रगतिः उद्देश्येन मिलति, प्रकृतिश्च विकासं पोषयति इत्यस्मिन् कार्यक्रमे भागं ग्रहीष्यति। सः राज्ये कासाञ्चित् विकास परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। केन्द्रप्रशासनेन 14 शारदीयशस्यानां न्यूनतम समर्थन मूल्यं MSP इति वर्धापितम्। वार्तां सूचयन् नवदिल्ल्याम् उत्तराह्णे सूचना प्रसारण मन्त्री अश्विनी वैष्णवः उक्तवान् यत् प्रशासनं शारदीयशस्यानां 25,200 तः 26,200 न्यूनतमं समर्थनमूल्यं वर्धापितवत्, येन उत्पादस्य पारिश्रमिकं निर्धारणं स्यात्। CACP की रिपोर्ट पर 2025-26 के खरीफ मार्केटिंग सीजन के लिए आज कैबिनेट में MSP अप्रूव हुआ है। टोटल अमाउंट इसका 2,07,000 करोड़ के आसपास का एस्टिमेट किया गया है और प्रधानमंत्री श्री नरेंद्र मोदी जी ने प्रतिबद्धता दिखाई है किसानों को उनकी कॉस्ट के ऊपर 50% मिनिमम मार्जिन मिले, उसका ध्यान रखा गया है। तो जितने भी क्रॉप्स हैं, हर एक क्रॉप के लिए कॉस्ट प्लस 50% इस चीज का ध्यान रखा गया है। प्रधानमन्त्रिणा स्वतन्त्रता सेनान्याः विनायक दामोदर सावरकरस्य जयन्त्यां तस्मै श्रद्धाञ्जलिः अर्पितः। श्रीमोदी जनसञ्चारे दृश्य श्रव्यपुटकं दर्शितवान्। असौ उक्तवान् यत् स्वतन्त्रतायाः क्रान्त्यां वीर सावरकरस्य अद्वितीयं साहसं संघर्षगाथां कृतज्ञं राष्ट्रं विस्मर्तुं नैव शक्नोति। सावरकर जी का व्यक्तित्व विशेषताओं से भरा था। शस्त्र और शास्त्र दोनों के उपासक, संवेदनशील कवि होने के साथ साथ वे साहसिक क्रांतिकारी भी थे। कविता और क्रांति दोनों को साथ लेकर चले। यह वीर सावरकर ही थे जिन्होंने निर्भीक होकर लिखा कि 1857 में जो कुछ भी हुआ वो कोई विद्रोह नहीं था, बल्कि आजादी की पहली लड़ाई थी। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेश सचिवः विक्रम मिसरी
अद्य अमेरिकायाः अवरसचिवेन जेफ्री केसलरेण सह अमिलत्। अस्य उद्देश्यं महत्वपूर्ण प्रविधिषु सहयोगोऽस्ति। उभौ भारत अमेरिकयोः रणनीतिगत व्यापारवार्तायां शीघ्र आयोजनविषये चर्चां कृतवन्तौ, येन प्रविधि व्यापारयोः क्षेत्रे सहयोगः सुदृढः भवेत्। गतवर्षे संयुक्तराष्ट्रे सेवमानाभ्यां भारतीय शान्ति सैनिकाभ्यां मरणोपरान्तं सम्मानं भविष्यति। ब्रिगेडियर जनरल अमिताभ झाः इत्यस्मै आरक्षिभटाय संजय सिंहाय च श्वः मरणोपरान्तं डैग हैमरशोल्ड पदकेन सम्मानं करिष्यते। भारतं संयुक्तराष्ट्र शान्तिस्थापना अभियानेषु कर्तव्यवस्त्रधारिणां चतुर्थं बृहत्तमं योगदानं ददाति। जनतादल यूनाइटेड दलस्य संजय झाः सांसदस्य नेतृत्वे संसदीय प्रतिनिधिमण्डलम् अद्य इंडोनेशियायाः राजधानीं जकार्तां सम्प्राप्नोत्। अयं भारतस्य ऑपरेशन सिन्दूर अभियानविषये कृतस्य कूटनीतिकप्रयासस्य भागोऽस्ति। कांग्रेस दलस्य सांसदस्य शशि थरूरस्य नेतृत्वे पनामां सम्प्राप्नुवत्। भारतीयं शिष्टमण्डलं तत्रत्येन संसदस्य अध्यक्षेण डाना कास्टानेडा अनेन सह उपवेशनम् अकरोत्। It was an action of retribution, not the first salvo in a long war. We just wanted to send a clear message to the terrorists. We conducted the strikes at night between 1:05 and 1:30 in the middle of the night, so there would be very few civilians around at that time. Second, we refused to touch any government facilities, even any Pakistani military facilities and any civilian facilities, only known terrorist bases. एलन मस्क इत्यस्य स्पेस एक्स इत्यस्य अद्य प्रातः मेगा रॉकेट स्टारशिप इत्यस्य तृतीयं परीक्षणं प्रथम-द्वितीयाभ्यां सदृशम् एव असफलं जातम्। उड्डयनकाले केषाञ्चित् निमेषाणाम् अनन्तरमेव प्रक्षेपास्त्रस्य सम्मुखे काचित् समस्या समागता, अतः तस्मिन्नेव काले तत् नष्टम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य एन्.टी. रामारावस्य जयन्त्यां तस्मै श्रद्धाञ्जलिः प्रदत्तः। जनसञ्चारमाध्यमेन मोदी अलिखत् यत् असौ समाजसेवी आसीत्। सः निर्धनस्य वञ्चितवर्गाणां च कृते सशक्तं प्रयासम् अकरोत्, अतः सः प्रशंसायाः पात्रम् आसीत्। श्वः जम्मूकश्मीरस्य सीमवर्तिषु जनपदेषु नागरिकरक्षायाः अभ्यासः भविष्यति। एषः अभ्यासः गुजरात, राजस्थान, पञ्जाब, जम्मूकश्मीर प्रदेशेषु भविष्यति। अभ्यासस्य समये अधिकारिणः आपत्कालिकस्थितीनां निवारणाय आवश्यककौशलेन प्रतिभागिभ्यः सुसज्जीकरणाय प्रदर्शनानि, प्रशिक्षणसत्राणि च प्रयास्यन्ति। विभिन्न धार्मिक संघटनानां, सर्वकारीय विभागानां, एनसीसी कैडेट्जनानां, एनएसएस स्वयंसेवकानां च स्वयंसेवकाः अभ्यासे भागं गृह्णन्ति। ऋतुविभागेन प्रोक्तं यत् अस्य वर्षस्य प्रावृट्काले अशेषे देशे सामान्यात् अधिका वर्षा सम्भाव्यते। विभागस्य महानिदेशकः मृत्युञ्जय महापात्रा प्रोक्तवान् यत् जूनतः सितम्बर मासं यावत् वर्षा सामान्यतः अधिका सम्भाव्यते। वर्षा महाराष्ट्रस्य अनेकेषु भागेषु निरन्तरं प्रभाविता। IMD इत्यनेन चतुर्णां मण्डलानां रत्नागिरी, सिन्धुदुर्ग, कोल्हापुरी, सांगली इत्येतेषां कृते रक्तवार्णिकी सञ्चेतना प्रसारिता। हॉकी स्पर्धायाम् अर्जेन्टीनायाः रोसारी क्षेत्रे चतुर्णां देशानां स्पर्धा श्रृङ्खलायां तृतीयस्यां स्पर्धायां भारतीय कनिष्ठ महिला दलं तत्रत्यम् अर्जेन्टीना देशं 2-0 पुरस्तात् पराजितवत्। अर्जेन्टीना देशः प्रथमपादोपान्त्यचक्रे मिलिग्रोस डेल वेले इत्यस्य गोल अर्थात् लक्ष्यसन्धानेन सुदृढः प्रारम्भः जातः। कनिका 44 निमेषेषु समानं कृतवती। शुक्रवासरे आगामिन्यां स्पर्धायां भारतं चिलीं सम्मुखीकरिष्यति। इति वार्ताः।